जेजीयतां संस्कृतं मनुष्याणां वाक् इति विशिष्टं स्थानं संभाविते शास्त्रेषु तत्र हास्यस्य प्रयोजनानि स्फुटं शच्यन्ते अधम मध्यम उत्तम भेदात् उत्तमे अपि अधमोत्तम मध्यमोत्तम उत्तमोत्तम भेदेन प्रयोजनानि चित्यन्ते हास्यस्य अदनम् अधम प्रयोजनम् पूजनम् मध्यम प्रयोजनम् भाषणम् तु उत्तम प्रयोजनम् भाषणे अपि व्यवहरणम् अधमोत्तमम् गानम् मध्यमोत्तमम् निष्कलंकेन मनसा निर्विकल्पेन च मनसा निष्प्रयोजनात्मक स्वयं प्रयोजनात्मक निरवधिक भक्त्या समन्वितं भगवतः स्तवनम् उत्तमोत्तमम् प्रयोजनम् एवं भाषणस्य परम प्रयोजनम् परिपूर्ण विकसित प्रयोजनम् अनितर साधारण विशिष्ट प्रयोजनम् उद्यते भगवतः स्तवनमेव अतः किमु क्रियेत